एवम् अविरुद्धः प्रत्यगात्मन्यपि अनात्माध्यासः तम् एतम् एवं लक्षणम् अध्यासं पंडिताः अविद्येति मन्यन्ते इति। तम् एतम् इदानीम् उक्तम् अध्यासम् एवं लक्षणम् अध्यासं पंडिताः अविद्येति मन्यन्ते। कथम्? अविद्या कार्यं खलु अध्यासः। अविद्या कार्यत्वात् अविद्या इति वदन्ति इति योजयितुं शक्यते। अथवा पंडिताः इति अनेन योगिनः गृह्यन्ते, योगशास्त्रविदः। योगशास्त्रे अध्यास एव अविद्या। सूत्रमेव तथा अस्ति। पातञ्जलं योगसूत्रं तथा अस्ति। किम्? अनित्य अशुचि अनात्मसु नित्य शुचि आत्मख्यातिरविद्या इत्यस्ति। अनित्यं नित्यत्वेन विज्ञायते, अशुचि शुचित्वेन विज्ञायते, अनात्मा आत्मत्वेन विज्ञायते इत्यस्य अर्थः कः? अध्यासं प्राप्नोति इत्यर्थः। एवञ्च अन्यथा ज्ञानम्, इदम् अन्यथा ज्ञानम् अविद्या इति तेषां व्यवहारः अस्ति। तस्मात् तन्मतानुसारेण इदम् एतम् एवं लक्षणम् अध्यासं पंडिताः अविद्येति मन्यन्ते इति। तद्विवेकेन च वस्तुस्वरूपावधारणं विद्याम् आहुः। तद्विवेकेन, विवेकेन वस्तुस्वरूपावधारणम्। एवं तद्विवेकेन इत्युक्ते अविद्याशब्देन इदानीं पंडितानां मतं स्वीकर्तव्यं। पंडिताः इति योगिनः गृहीताः। अध्यासः, अध्यासः खलु अविद्या। तर्हि आध्यासिकं रूपं विहाय वस्तुनः यत् स्वरूपावधारणं तद्विद्या इति उच्यते। शुक्तौ रजतभ्रमकालेपि अधिष्ठानं विज्ञायते, परन्तु आध्यासिकेन रूपेण सः विज्ञायते, विवेकेन न ज्ञायते। तर्हि आध्यासिकं रूपं विहाय केवलस्य वस्तुनः यत् स्वरूपज्ञानं तद्विद्या इति च वदन्ति। अध्यस्तं विहाय, अध्यस्तं विहाय केवलस्य अध्यस्ताद् विवेकेन वस्तुनः स्वरूपावधारणं विद्याम् आहुः। तत्र एवं सति यत्र यदध्यासः तत्कृतेन दोषेण गुणेन वा अणुमात्रेणापि सः न सम्बध्यते। सः इत्युक्ते अधिष्ठानम् अध्यस्तेन रूपेण वस्तुतो न सम्बध्यते, तत्कृतेन गुणेन दोषेण वा। अध्यस्तस्य पदार्थस्य ये विशेषाः ते विशेषाः अधिष्ठाने न वस्तुतः न आयान्ति। शतवारं सर्पभ्रमे जातेपि रज्जुः रज्जुरेव भवति, सर्पस्य स्वल्पः स्वभावः तस्य आगतः इति तु न भवति। तत्र एवं सति यत्र यदध्यासः तत्कृतेन अध्यासकृतेन दोषेण गुणेन वा अणुमात्रेणापि स्वल्पांशेनापि सः न सम्बध्यते। अधिष्ठानं न सम्बध्यते। अध्यासकृतेन इति अस्ति, तत्कृतेन अस्तु, अध्यस्तकृतेन, अध्यस्तकृतेन, अध्यस्त अध्यासकृतेन लभ्यते, अध्यासकृतेन इति अपेक्ष्यते, परन्तु साक्षात् अध्यस्तकृतेन इति लभ्यते। भवतु तत्र तात्पर्यं तावदेव। तम् एतम् अविद्याख्यम् आत्मानात्मनोरितरेतराध्यासं पुरस्कृत्य सर्वे प्रमाणप्रमेयव्यवहाराः लौकिकाः वैदिकाश्च प्रवृत्ताः सर्वाणि च शास्त्राणि विधिप्रतिषेधमोक्षपराणि इति इदानीं प्रतिज्ञा क्रियते एका। अनन्तरं सा प्रतिज्ञा उपपद्यते। किमस्ति? तम् एतम् अविद्याख्यम् आत्मानात्मनोरितरेतराध्यासः अध्यासम्। अविद्याख्यः आत्मानात्मनोरितरेतराध्यासः। अविद्या इति शब्देन परैः प्रतिपाद्यमानः आत्मानात्मनोः इतरेतराध्यासः
तं पुरस्कृत्यैव सर्वे प्रमाणप्रमेयव्यवहाराः लौकिकाः वैदिकाश्च प्रवृत्ताः इति। व्यवहाराः सर्वेपि तत्र सङ्कोचो न कर्तव्यः। लौकिकाः व्यवहाराः भोजनादयः, वैदिकाः व्यवहाराः यागादयः, सर्वेपि एते व्यवहाराः अध्यासं पुरस्कृत्य एव प्रवर्तन्ते, अन्यथा नैव कुर्वन् न कारयन् इति आत्मज्ञानी न प्रवर्तते। शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते इत्युक्तम्। यदि किञ्चित् चेष्टा दृश्यते तत् करोति इति वक्तुं न शक्यते। करोति इति कदा व्यवहारः? अहं करोमि इति अभिमानपूर्वकम् एतत् फलं मे भवतु इति इच्छापूर्वकं यदि किञ्चित् चेष्टते तदा करोति इति व्यवहारः। प्रारब्धवशात् चलति इत्युक्ते करोति इति व्यवहारो नास्ति। तस्मात् सर्वेपि व्यवहाराः जीवन्मुक्तं विहाय जीवन्मुक्तपुरुषं विहाय अन्यस्य सर्वस्यापि सर्वविधोऽपि व्यवहारः किम् अध्यासमूलकः। अविद्या इति पृथक् नास्ति योगिनां मते। अध्यासस्य कारणीभूता अविद्या अस्माभिरुच्यते। योगिनां मते अध्यासस्य कारणीभूता काचन अविद्या नाङ्गीक्रियते। पूर्व अध्यास एव उत्तरोत्तर अध्यासस्य कारणं तावदेव। तत्र उपादानम् इति विचारः नास्ति। पूर्व अध्यासेन उत्तरोत्तर अध्यासः जायन्ते। सर्वेपि अध्यासः अनादयः। अध्यासपरम्परा अनादिः। सर्वेपि अध्यासः इति न, प्रवाहतः अनादिः तावदेव। अविद्या इति किञ्चित् नास्ति। तर्हि तम् एतम् अविद्याख्यम् आत्मानात्मनोरितरेतराध्यासं पुरस्कृत्य सर्वे प्रमाणप्रमेयव्यवहाराः लौकिकाः वैदिकाश्च प्रवृत्ताः। सर्वाणि च शास्त्राणि विधिप्रतिषेधमोक्षपराणि। विधिप्रतिषेधपरं शास्त्रम् इत्युक्ते कर्मकाण्डं, मोक्षपरं शास्त्रम् उपनिषत्। तदपि सर्वाणि शास्त्राणि विधिप्रतिषेधमोक्षपराण्यपि शास्त्राणि अध्यासं पुरस्कृत्य एव प्रवर्तमानानि इत्युक्तम्। तत्र इदानीम् इयं प्रतिज्ञा कृता। एतत् कथं सङ्गच्छते? किम्? न न न, विधिपराणि प्रतिषेधपराणि मोक्षपराणि च सर्वाणि शास्त्राणि इत्यस्य व्याख्यानं। शास्त्रं द्वेधा, प्रवृत्तिपरं निवृत्तिपरं च। प्रवृत्तिपरं निवृत्तिपरं च इत्युक्ते कर्मकाण्डे एका निवृत्तिरस्ति, सा अन्या। प्रतिषेधशास्त्रं निवृत्तिपरम् इत्युच्यते, तदन्यत्। इदं संसारनिवृत्तिपरम् उपनिषत्शास्त्रं। किम् एवं संसारस्यैव निवृत्त्यर्थम् एकं शास्त्रं। तत्र कर्मकाण्डेपि द्वेधा अस्ति, प्रवृत्तिपरं निवृत्तिपरम्। तद्भिन्नं। विधिप्रतिषेधमोक्षपराणि। तदानीं शङ्का क्रियते, कथं पुनरविद्यावद्विषयाणि प्रत्यक्षादीनि प्रमाणानि शास्त्राणि चेति? अविद्यावद्विषयाणि प्रत्यक्षादीनि प्रमाणानि शास्त्राणि च इति कथम् अस्माभिरवगन्तुं शक्यते? अविद्यां निवर्तयितुं खलु शास्त्रं प्रवर्तते। इत्युक्ते सम्यगेव, अविद्यावद्विषयाणि इत्युक्ते किम्? अविद्यावन्तम् उद्दिश्यैव प्रवर्तमानानि, अविद्यावन्तम् आश्रित्यैव प्रवर्तमानानि। अत्र विषयशब्दः आश्रयपरतया अपि उच्यते। अविद्यावान् पुरुषः यः वर्तते, अत्र शङ्का कुतः इत्युक्ते अविद्यावद्विषयकानि इत्यस्य मया पूर्वोक्तरीत्या यदि स्वीक्रियते तर्हि शङ्कायाः अवकाशो नास्ति। किम्? अविद्यावन्तम् उद्दिश्य प्रवर्तमानानि इत्युक्ते सम्यक् भवतु। अविद्यावन्तमेव उद्दिश्य, अविद्यां निवर्तयितुं किल शास्त्रं प्रवर्तते। अविद्यावन्तम् उद्दिश्य शास्त्रं प्रवर्तते, प्रमाणानि प्रवर्तन्ते इति सम्यक्।
परन्तु अत्र तदपेक्षया अधिका विवक्षा वर्तते। अविद्यावन्तमेव आश्रित्य प्रमाणानि प्रवर्तन्ते इति। अत्र विषयशब्दः आश्रयपदम्। अविद्यावन्तं पुरुषम् आश्रित्यैव प्रमाणानि प्रवर्तन्ते। इदानीं शङ्का भवति, अविद्यावतः प्रमाणं यत्र न प्रवर्तते सः खलु अविद्यावान् भवति। अविद्या कुतः तव इत्युक्ते प्रमाणं न प्रवर्तते मयि, प्रमाणस्य व्यापारो न लब्धः, अतएव खलु अविद्या तिष्ठति। प्रमाणव्यापारे सति अविद्या निवर्तते इति किल वक्तव्यं। तर्हि अविद्यावन्तम् आश्रित्य एव प्रमाणव्यवहारः प्रवर्तते इति कथम् इति शङ्का भवति। अन्यथा शङ्का योजयितुं न शक्यते। अतः विषयशब्दः अत्र आश्रयपरः। बहुत्र भाष्ये आश्रयः इत्यर्थे विषयः इति शब्दः प्रयुज्यते। तर्हि एवं शङ्का उत्थापनीया, प्रमाणमपि अविद्यावन्तम् आश्रित्य प्रवर्तन्ते इति कथम् इति, शास्त्रमपि तथैव इति कथम् इति चेत् तत्र अस्माकं तु उत्तरं प्रसिद्धमस्ति। यतः यस्य कस्यापि कश्चित् व्यापारः तत्र वर्तते चेत् अविद्यावत्येव सः भवति, अविद्यारहिते तु सः न भवति। तदिदानीं विस्तरेण व्युत्पाद्यते। उच्यते देहेन्द्रियादिषु अहं ममाभिमानविहितस्य प्रमातृत्वानुपपत्तौ प्रमाणप्रवृत्त्यनुपपत्तेः इति। प्रमाणं यत्र प्रवर्तते सः खलु प्रमाता इति उच्यते। प्रमाणं यस्मिन् यं पुरुषम् आश्रित्य प्रमाणं प्रवर्तते सः प्रमाता इत्युच्यते। कः तर्हि प्रमाता? कश्चन आत्मा। आत्मा स्वभावतः असङ्गः, तस्य प्रमातृत्वं स्वाभाविको धर्मो न। तर्हि प्रमातृत्वं कदा तस्य भवति? देहेन्द्रियादिषु अहं ममाभिमाने सत्येव भवति। देहेन्द्रियादिषु अहम् इत्यभिमानः, मम देहः इत्यभिमानः, मम इन्द्रियमित्यभिमानः। अभिमानो नाम अध्यास एव, देहाध्यासः, इन्द्रियाध्यासः। एतत् सर्वं विना आत्मा केवलः आत्मा प्रमाता न भवति, असङ्गत्वम्। अतः देहेन्द्रियादिषु अहं ममाभिमानरहितस्य प्रमातृत्वं नोपपद्यते। यदि प्रमातृत्वं न भवति तर्हि प्रमाणानां प्रवृत्तिर्न भवति। अतः प्रमातृत्वानुपपत्तौ प्रमाणप्रवृत्त्यनुपपत्तेः तदेव उपपादयति। न हि इन्द्रियाण्यनुपादाय प्रत्यक्षादिव्यवहारः सम्भवति। प्रत्यक्षादिव्यवहाराय इन्द्रियादिकम् अपेक्षते, इन्द्रियादीनां प्रवृत्तिरपेक्षते इति। तर्हि इन्द्रियादीनां प्रवृत्त्यर्थं प्रथमतः इन्द्रियादीनाम् आत्मनि अध्यासः अपेक्षते। एवम् इन्द्रियादीनाम् आत्मनि अध्यासः अपेक्षते। यदा आत्मनि अध्यासो भवति तदानीं तानि प्रवर्तन्ते। अधिष्ठाता अपेक्षते, प्रेरयिता अपेक्षते। आत्मनस्तु प्रेरयितृत्वं केनोपनिषदि उक्तरीत्या स्थितिमात्रेण प्रेरयितृत्वं, परन्तु तत्र अध्यासः अपेक्षते, सम्बन्धविशेषः अपेक्षते, अन्यथा न प्रवर्तयति। तर्हि देहेन्द्रियादिषु अहं ममाभिमानरहितस्य प्रमातृत्वानुपपत्तौ प्रमाणप्रवृत्त्यनुपपत्तेः न हि इन्द्रियाण्यनुपादाय प्रत्यक्षादिव्यवहारः सम्भवति, न च अधिष्ठानमन्तरेण इन्द्रियाणां व्यवहारः सम्भवति। अस्माकं प्रत्यक्षादिव्यवहारस्तु इन्द्रियाणि विहाय न भवति। इन्द्रियाणां व्यवहारस्तु अधिष्ठानं विना न भवति। इन्द्रियाणां व्यवहारो नाम व्यापारः। इन्द्रियाणां व्यापारस्तु अधिष्ठानं विना न भवति। अधिष्ठानं नाम प्रेरयितारं विना, प्रेरयितारं चेतनं विना न भवति। कोऽसौ चेतनः? आत्मा एव। आत्मनः वास्तविकस्वभावकः असङ्गत्वम् इति। तस्मात् स्वभावतः आत्मा इन्द्रियाणि प्रेरयति इति न, इन्द्रियाणां तत्र अध्यासे जाते तदा प्रेरयति, अन्यथा न प्रेरयति इति। न च अधिष्ठानमन्तरेण इन्द्रियाणां व्यवहारः सम्भवति, न च अनध्यस्तात्मभावेन देहेन कश्चित् व्याप्रियते। अनध्यस्तात्मभावेन देहेन, देहे अध्यस्तात्मभावः अपेक्षते। आत्माध्यासः, देहे आत्माध्यासः, आत्मनि देहाध्यासः। एतत् सर्वं विहाय कश्चित् पुरुषः व्याप्रियते इति भवति वा? न भवति। सुषुप्तौ न व्याप्रियते, न चेष्टते। किमर्थमित्युक्ते देहेन्द्रियादि अध्यासो नास्ति।
अनेन ज्ञायते देहेन्द्रियाद्यध्यासं विना कश्चिदपि व्यापारो न भवति इति ज्ञायते। न च एतस्मिन् सर्वस्मिन् असति असङ्गस्य आत्मनः प्रमातृत्वम् उपपद्यते। असङ्गस्य आत्मनः एतस्मिन् सर्वस्मिन् असति अध्यासे अविद्यमाने इत्यर्थः। एवञ्च देहेन्द्रियादीनाम् अध्यासः पश्यतु अधिष्ठानं नाम अध्यस्तात्मभावे देहे वृत्तित्वम् अपेक्षते इन्द्रियाणाम्। अध्यस्तात्मभावो देहः अध्यस्थः आत्मभावः यस्मिन् एवं चेतनत्वेन प्रतीयमाने देहे चेतनत्वेन प्रतीतिः अध्यासबलात् खलु आत्माध्यासादेव। तर्हि आत्माध्यासवति देहे एव इन्द्रियाणि कार्यकराणि भवन्ति। एतद् मरणानन्तरं सूक्ष्मशरीरं स्थूलशरीरात् बहिर्गतम् इदानीं तस्य प्रत्यक्षादिव्यवहारः नास्ति इन्द्रियाणां न पश्यति। स्थूलशरीरमपि तथैव शेते तस्य चेष्टा नास्ति इत्युक्ते आत्मभावः अध्यस्तश्चेदेव आत्मभावः आत्मप्रतिबिम्बः अपेक्षते तच्च सूक्ष्मशरीरं विना न भवति। सूक्ष्मशरीरं स्थूलशरीरात् बहिर्गतं तर्हि इतः परम् आत्मप्रतिबिम्बो नास्ति तत् घटवद् भविष्यति इत्येव। तर्हि असङ्गस्य आत्मनः प्रमातृत्वं स्वाभाविकं नास्ति। अध्यासबलादेव इन्द्रियादि अध्यासे सति प्रमातृत्वं भवति। प्रमातृत्वे सति प्रमाणव्यापारो भवति। प्रमाणव्यापारे सति अनुकूलं वा प्रतिकूलं वा विज्ञानं जायते। अनुकूलं वा प्रतिकूलं वा विज्ञानं प्राप्य वयं प्रवर्तामहे निवर्तामहे वा। अनुकूले सति प्रवर्तन्ते प्रतिकूले सति ततः निवर्तन्ते। अयं लोकव्यवहारः इति स्थितं। शास्त्रव्यवहारोऽपि अयमेव एवमेव। शास्त्रं किञ्चित् बोधयति तद् अनुकूलं प्रतीयते चेत् तत्र प्रवर्तते प्रतिकूलं प्रतीयते चेत् ततः निवर्तते एवमेव। एवञ्च मोक्षपरमपि शास्त्रं तथैव। मोक्षपरं शास्त्रं मोक्षस्य मार्गम् उपदिशति किं सर्वोऽपि तत्र प्रवर्तते वा न प्रवर्तते। तत्र मोक्षः मम अनुकूलः न संसारनिवृत्तिर्मास्तु इति यः मन्यते सः तत्र श्रवणादिषु न प्रवर्तते इत्येवं सर्वेषां शास्त्राणामपि अविद्यावन्तम् आश्रित्य एव प्रवृत्तिः इति। तस्मात् अविद्यावद्विषयाण्येव प्रत्यक्षादीनि प्रमाणानि शास्त्राणि च इति पुनः निगमनं क्रियते। पूर्वं प्रतिज्ञा कृता इदानीं निगमनं क्रियते। कथं निगमनम् आगतम्? अध्यासं विना व्यवहारो न भवति इति निर्णीतम्। अध्यासस्तु अविद्यां विना न भवति इति कृत्वा अविद्यावद्विषयाण्येव प्रत्यक्षादीनि प्रमाणानि शास्त्राणि च इति निर्णीतम्। तथा मास्तु तत् अन्येषामपि प्रसिद्धिरस्ति इति दर्शयितुं तदुक्तम्। यद्यपि तेषाम् अध्यासकारणीभूता अविद्या अन्या नास्ति योगशास्त्रे परन्तु अविद्या इति शब्देन व्यवह्रियमाणः कश्चित् अस्ति किल इति अस्माकं तु तदुपरि किञ्चित् चिन्तनीयमस्ति। केवलम् अध्यासमात्रं न पर्याप्तं तस्य कारणीभूता अविद्या अपि अपेक्षते इति विशिष्य व्युत्पादनीयमस्ति तावदेव। न च जातं पश्वादिभिश्च विशेषात् इति। पश्वादिभिश्च अविशेषात् मनुष्याणां केषाम् अविशेषः इत्युक्ते मनुष्याणामपि मनुष्यास्तु विवेकिनः इति प्रसिद्धम्। अत एव मनुष्याणाम् अविद्या नास्ति इति भ्रमो भवति केषाञ्चित्। तथा न मनुष्याणामपि विवेकित्वेन प्रसिद्धानां मनुष्याणामपि अविद्या अस्ति एव। पश्वादिभिश्च अविशेषः पश्वादिभिः सह विशेषो नास्ति इति। पश्वादिभिः सह कोऽपि विशेषो नास्ति वा? तत्र कस्मिन् अंशे अविशेषः इति प्रथमतः वक्तव्यं। विवक्षितः अविशेषः विशेष विवेकाभावः इति न विवेकाभावः एव परन्तु कस्मिन् विवेकाभावः
कीदृशो विवेकाभावः विवक्षितः। आत्मनः असङ्गत्वविषये विवेको नास्ति। आत्मनः असङ्गत्वविषये विवेको नास्ति। असङ्गम् आत्मानं न पश्यति। अध्यासपूर्वको व्यवहारः उभयोर्साधारणः इति। अनुकूलविज्ञाने सति प्रवर्तन्ते, प्रतिकूलविज्ञाने सति निवर्तन्ते। अस्मिन् अंशे कोऽपि विशेषो नास्ति, तावदेव। किञ्चित् अनुकूलत्वेन प्रतीयते वा तर्हि प्रवर्तते, किञ्चित् प्रतिकूलत्वेन प्रतीयते चेत् निवर्तते। अस्मिन् अंशे कोऽपि विवेको नास्ति। विवेको वर्तते इति कस्मिन् विषये उच्यते इत्युक्ते किम् अनुकूलं किं प्रतिकूलम् इति महता यत्नेन विवेचयति मनुष्यः। किम् अनुकूलं किं प्रतिकूलम् इति तत् तावन्न विवेचयति सः, पश्यति। परन्तु तस्य प्रमेयमपि न्यूनं स्वल्पं। तस्य भोजनं चयनम् एतादृशमेव खलु अपेक्षते। अस्माकं तदपेक्षया बहुलो व्यवहारः वर्तते इति कृत्वा परीक्षणीयाः अंशाः अधिकाः वर्तन्ते। केवलं भोजने व्यवहारः शयने इत्यादिकं न। आहारनिद्रा भयमैथुनं च इत्युच्यते खलु। आहारनिद्रा भयमैथुनादिविषये तुल्यं, परन्तु तदपेक्षया भूयान् व्यवहारः अस्माकम् अस्ति इति कृत्वा वस्तुगत्या अनुकूले सति प्रवर्तन्ते प्रतिकूले सति निवर्तन्ते इति तुल्यं। परन्तु अनुकूलं प्रतिकूलम् इत्यत्र विवेचनीयाः अंशाः भूयान् वर्तते लोके अस्माकम् इति कृत्वा व्यवहारभूमिकायाः बाहुल्यात् वयं विवेकिनः इति बहु विचिन्त्य प्रवर्तामहे इति। सत्यमेव तद् नास्ति इति न, परन्तु बहु विचिन्त्यैव प्रवर्तनीयाः अनेके अंशाः अस्माकं पुरतः वर्तन्ते। तस्य तु तावन्नास्ति। किञ्चित् दृश्यते भोजनयोग्यं वा न वा इति पश्यति, तावदेव। तदपेक्षया तत्र अन्यत् कश्चित् पश्यति वा इति न पश्यति। अस्माकं तथा न, तद् भोजनयोग्यं वा इति पश्यामः तावदेव, तावन्मात्रं न। अन्यः पश्यति वा, अन्यः किं चिन्तयति, बहु आलोचनीयमस्ति इति कृत्वा विशेषः इति दृश्यते इति भाति, परन्तु स्थितिस्तु का इत्युक्ते एतावदेव इति। तदुच्यते पश्वादिभिश्च विशेषात्। यथा हि पश्वादयः शब्दादिभिः श्रोत्रादीनां सम्बन्धे सति शब्दादिविज्ञाने प्रतिकूले जाते ततो निवर्तन्ते अनुकूले च प्रवर्तन्ते। इदमेव उक्तम्। इन्द्रियाणां व्यापारं करोति पशुः। शब्दादिकं श्रूयते अथवा पश्यति, चक्षुषा पश्यति, श्रोत्रेण शृणोति, सर्वं तुल्यं। नासिकया जिघ्रति, किञ्चित् निर्णीयते तेन, तद् अनुकूलम् इति प्रतीयते, तर्हि प्रवर्तते, प्रतिकूलं चेत् निवर्तते। जातं। यथा हि पश्वादयः श्रोत्रादीनां सम्बन्धे सति शब्दादिविज्ञानं जायते, तद् प्रतिकूलं विज्ञानं जायते वा अनुकूलं विज्ञानं जायते वा इति विवेचयति। सोऽपि विवेचयति। प्रतिकूलम् इति प्रतीयते चेत् ततः निवर्तन्ते, अनुकूलम् इति प्रतीयते चेत् तावदेव। यथा दण्डो तत्र फलविशेषं दर्शयति। दण्डोद्यतकरं पुरुषम् अभिमुखमुपलभ्य मां हन्तुम् अयम् इच्छति इति पलायितुमारभन्ते पश्वादयः। दण्डोद्यतकरं पुरुषं पुरतः दृष्ट्वा अयं मां हन्तुम् आगच्छति इति भीत्या अयं प्रतिकूलः, अतः पलायितुमारभन्ते। हरिततृणपूर्णपाणिमुपलभ्य तं प्रत्यभिमुखी भवन्ति। हरिततृणम् आगच्छ इत्युक्ते गहुः आगच्छति इत्येवं हरिततृणपूर्णपाणिमुपलभ्य तं प्रति अभिमुखी भवन्ति पश्वादयः। एवं पुरुषाः अपि व्युत्पन्नचित्ताः पुरुषाः अपि। वयं सर्वे व्युत्पन्नाः इति कार्याकारि विवेकवन्तः इति अस्माकम् अभिमानः अस्ति खलु। अस्तु, तथापि व्युत्पन्नचित्ताः अपि पुरुषाः क्रूरदृष्टीन् आक्रोशतः खड्गोद्यतकरान् बलवतः उपलभ्य ततो निवर्तन्ते। खड्गोद्यतकरः अस्मान् प्रति आगच्छति इति मन्यताम्, अस्मदपेक्षया बलवांश्च वर्तते, तर्हि पलायन्ते इत्येव। पुरुषाः अपि व्युत्पन्नचित्ताः क्रूरदृष्टीन् आक्रोशं कुर्वतः
खड्गोद्यतकरान् सर्वत्र द्वितीया उपलभ्य इति तत्र अन्वयम् आक्रोशतः इति द्वितीया हरि एवं किल क्रूरदृष्टिं द्वितीया आक्रोशतः आक्रोशन् आक्रोशन्तौ आक्रोशन्तः आक्रोशन्तम् एवम् आक्रोशतः उपलभ्य खड्गोद्यतकरान् खड्गः हस्ते संस्थापितः अस्ति खड्गोद्यतकरः तान् बलवतः उपलभ्य ततो निवर्तन्ते तद्विपरीतान् प्रति प्रवर्तन्ते अतः समानः पश्वादिभिः पुरुषाणां प्रमाणप्रमेयव्यवहारः प्रमाणेन अनुकूलविज्ञानं वा प्रतिकूलविज्ञानं वा जायते अनुकूलं चेत् प्रवर्तते प्रतिकूलं चेत् निवर्तते अस्मिन् विषये समानम् कस्मिन् विषये असमानम् इत्युक्ते प्रमाणव्यापारः बाहुल्येन वर्तते अस्माकं निश्चेतव्याः अंशाः भूयांसः वर्तन्ते तावदेव तद् निश्चये जाते स्थितिः इयमेव निश्चयार्थमेव अनुकूलं वा प्रतिकूलं वा इति सर्वत्र विवेचनं क्रियते एतत् न कर्तव्यमिति न एवमेव कर्तव्यम् एतत् किमपि अनिष्टम् इति न तथैव कर्तव्यं परन्तु तथा अस्माभिः क्रियते विवेकपूर्वकं कार्याणि क्रियन्ते इति कृत्वा अविद्या नास्ति इति न मन्तव्यं विवेकः खलु अस्ति मम तर्हि मम अविद्या न स्यात् इति न अयं विवेकोऽपि अविद्यावशादेव इति विवेकं यतः प्रमाणेन वस्तुनिश्चयं विना प्रमाणेन वस्तुनिश्चयः खलु विवेकः इति उच्यते प्रमाणेन वस्तुनिश्चयाय प्रमाणानां प्रवृत्तिरपेक्षते प्रमाणानां प्रवृत्तिस्तु कदा भवति प्रमाणानां शरीराधिष्ठितानाम् आत्मन्यध्यासे सत्येव भवति शरीरावच्छेदेन आत्मन्यध्यासः अपेक्षते प्रमाणानाम् अन्यथा प्रमाणानां व्यापारो न भवति तर्हि विवेको न भवति अनुकूलं वा प्रतिकूलं वा निश्चेतुं न शक्यते तस्मात् उन्नतैर्भाव्यमिति न अनुकूलं वा प्रतिकूलं वा निश्चित्यैव प्रवर्तनीयं निन्दा क्रियते इति न मन्तव्यं परन्तु तावता अविद्या नास्ति इति न मन्तव्यं तव प्रमाणव्यवहाराय अपि अविद्यावत्वम् अपेक्षते यदि त्वम् अविद्यावान् नासि जीवन्मुक्तः तर्हि प्रमाणव्यापारः एवं न भवति प्रारब्धवशादित्येव प्रारब्धवशात् प्रवृत्तिपत्तेव इत्येव प्रमाणव्यापारो न भवति इति न परन्तु अभिमानवशात् प्रमाणव्यापारः इति नास्ति पश्वादीनां च प्रसिद्धः अविवेकपुरस्सरः प्रत्यक्षादिव्यवहारः तत्सामान्यदर्शनात् व्युत्पत्तिमतामपि पुरुषाणां प्रत्यक्षादिव्यवहारः तत्कालः समान इति निश्चीयते इत्युक्ते पश्वादिभिश्चाविशेषादिति पश्वादयः अत्र दृष्टान्तीकृताः पशुवत् इति व्युत्पन्नचित्तानामपि व्यवहारः अविद्यामूलकः पशुवत् पशूनां व्यवहारः अविद्यामूलकः इति तु लोके प्रसिद्धं पशूनां तु विवेको नास्ति इत्येव वयं वदामः खलु तस्मात् तद्वदेव अस्मिन् विषये साम्यमस्ति इति निर्णीयते पश्वादीनां च प्रसिद्धः अविवेकपुरस्सरः प्रत्यक्षादिव्यवहारः तत्सामान्यदर्शनात् व्युत्पत्तिमतामपि पुरुषाणां प्रत्यक्षादिव्यवहारः तत्कालः समान इति निश्चीयते तत्कालः समानः इति निश्चीयते किमर्थम् उक्तम् इत्युक्ते अन्यकाले कदाचित् शास्त्राध्ययनकाले एते व्युत्पन्नचित्ताः आत्मनः असङ्गत्वविषये निरूपणं कुर्वन्ति पण्डिताः वाक्यार्थकाले आत्मनः असङ्गत्वविषये निरूपणं कुर्वन्ति इति कृत्वा तेषाम् असङ्गत्वं ज्ञातमिति न मन्तव्यं व्यवहारः कीदृशः इति द्रष्टव्यं तर्हि व्यवहारस्तु अस्ति अनुकूलं प्रतिकूलम् इति विभागं कुर्मः खलु लोके अनुकूलं प्रतिकूलम् इति विभागः क्रियते सर्वत्र जीवन्मुक्तानाम् अयं विभागः नास्ति इदं मम अनुकूलम् इदं प्रतिकूलम् इति अयं विभागः एव नास्ति जीवन्मुक्तभिन्नानां सर्वेषामपि मुमुक्षूणामपि अत एव मोक्षशास्त्रमपि इत्युक्तं मोक्षशास्त्रमपि अविद्यावन्तं पुरस्कृत्य एव प्रवर्तते मोक्षशास्त्रमपि यतः मुमुक्षुमुद्दिश्य खलु प्रवर्तते मुमुक्षोरपि इदं मम अनुकूलम् इदं प्रतिकूलम् इति विभागः अस्ति लौकिकेषु विषयेषु सः कदाचित् अनादरवशात् तद्वा भवतु एतद्वा भवतु इति वदेत् किम् इदं भुज्यते वा तद्भुज्यते वा
इति पृष्टे तद्वा एतद्वा वयं तु तत्रापि विवेचनं कुर्मः एतदेव वस्तु तन् मास्तु इति अयं तु विशेषः अधिकः मुमुक्षोः तथापि मोक्षस्य अनुकूलं मोक्षस्य प्रतिकूलम् इति विभागः तस्यापि अस्ति तत्र विवेकपूर्वकमेव सः प्रवर्तते अन्यथा पुरुषार्थो न स्यात् एवञ्च पुरुषार्थम् उद्दिश्य प्रवर्तमानानां सर्वेषामपि अविद्यावत्वनिश्चयः अस्ति अविद्यावत्वमेव निश्चीयते इति प्रकरणार्थः अन्ततो गत्वा शास्त्रीये तु व्यवहारे यद्यपि बुद्धिपूर्वकारी न अविदित्वा आत्मनः परलोकसम्बन्धमधिक्रियते अत्र किञ्चित् अवतारिकां वदामि इदानीं कश्चित् पृच्छेत् विधिप्रतिषेधपराणि शास्त्राणि मोक्षपराणि च शास्त्राणि अविद्यावन्तमाश्रित्य प्रवर्तन्ते इति तु कथं वक्तुं शक्यते इति वस्तुगत्या कथमिति सम्यगेव उक्तम् इदानीं तथापि तत्र ईषत् किम् असन्तुष्ट्या कश्चित् पृच्छति आत्मानात्मविवेकं विना कथं वैदिकेषु कर्मसु प्रवृत्तिः शरीरमेव आत्मा इति यः मन्यते चार्वाकमतं तथैव स्वीकरोति सः इदं सर्वं व्यर्थमित्येव चिन्तयति यतः कालान्तरभाविफलमित्येव नास्ति शरीरे पतिते सर्वं नष्टं समाप्तमिति मन्वानस्य अदृष्टम् उद्दिश्य प्रवृत्तिरेव न भवति अदृष्टद्वारकेषु फलेषु प्रवृत्तिरेव न भवति तर्हि देहव्यतिरिक्त आत्मज्ञानं विना वैदिकेषु कर्मसु अधिकारो न लभ्यते देहव्यतिरिक्तः आत्मा इति निश्चेतव्यम् अन्यथा न भवति कपटाः कुर्युः ईश्वर निश्चयोपि नास्ति तथापि परान् प्रदर्शयितुं कदाचित् कुर्युः तेन तस्य किञ्चित् धनलाभो वर्तते चेत् कुर्युः वस्तुगत्या तत् युक्तं नास्ति खलु वस्तुगत्या कश्चित् शुद्धं वैदिकं कर्म अनुतिष्ठति इत्युक्ते सः शरीरातिरिक्तम् आत्मानं निश्चित्य करोति इत्येव तर्हि तस्य विवेकः वर्तते किल सः सोऽपि अविवेकी इति कथं शरीरात्मविवेकशून्यः अविवेको नाम अत्र शरीरात्मविवेकशून्यः अयं तु शरीरात्मविवेकवान् इति खलु वक्तव्यम् अन्यथा तत्र वैदिकेषु लौकिकेषु भवतु वैदिकेषु प्रवृत्तिर्न स्यात् भवता तु विधिप्रतिषेधमोक्षशास्त्राण्यपि अविद्यावद्विषयाणि विवेकं विनैव विवेकरहितानामेव तत्र प्रवृत्तिः इति भवता उच्यते मोक्षशास्त्रं विधिप्रतिषेधादि कर्मकाण्डशास्त्रं सर्वमपि अविद्वांसमेव आश्रित्य प्रवर्तन्ते विवेकशून्यानेव आश्रित्य प्रवर्तन्ते इति भवता कथम् उच्यते एते सर्वे विवेकिनः खलु इति अस्य समाधानं किं वक्तव्यम् न पश्यन्तु आत्मानात्मविवेकः अस्ति वा इति पृष्टे शरीरम् आत्मा न इति विवेकस्तु अस्ति अङ्गीकुर्मः शरीरातिरिक्तस्य आत्मनः स्वभावः कः असङ्गत्वविषये विवेकः अपेक्षते इति नास्ति शरीरातिरिक्तः अहं कर्ता भोक्ता च अयं विवेकः एव आवश्यकः आत्मनः असङ्गं स्वरूपं निश्चित्य कर्मसु प्रवृत्तिः इति अस्ति वा आत्मनः असङ्गं स्वरूपं यदि निश्चितं तर्हि कर्मसु अधिकारविलोप एव भविष्यति तस्य पुनः कर्माधिकारो नास्ति तर्हि कर्माधिकारः कियत्पर्यन्तम् इत्युक्ते शरीरातिरिक्तस्य आत्मनः निश्चयः अपेक्षते स च आत्मा कर्तृत्वभोक्तृत्वादिमान् इति भ्रमश्च अपेक्षते सः भ्रमः अपेक्षते तदा एव सम्यक् प्रवृत्तिर्भवति एवं खलु मया सम्यक् न पठ्यते चेत् ममैव पराजयो भवति इति निश्चयः अपेक्षते खलु अन्यथा तत्र पठने प्रवृत्तिर्न भवति अतः असङ्गस्वरूपविषये विवेकः अस्ति इति मया तादुच्यते इति भाष्यकारैः किमुच्यते अविद्या वर्तते इत्युक्ते असङ्गं स्वरूपं न जानाति इत्यर्थः किमपि न जानाति इति न शरीरातिरिक्तम् आत्मानं सम्यक् जानाति तस्य स्वरूपम् असङ्गं स्वरूपम् इति तु न जानाति तदेव उक्तम् अयं विशेषस्तु पश्वादिभिः सह वर्तते च पश्वादिभिश्च अविशेषादिति यद्यपि उक्तं परन्तु कश्चित् विशेषोऽप्यस्ति
शरीरातिरिक्तम् आत्मानं निश्चिन्वन्ति एते खलु पश्वादयस्तु तन्न कुर्वन्ति अस्मिन् अंशे विशेषे सत्यपि असङ्गम् आत्मानं न जानाति इत्यस्मिन् अंशे अविशेषः इति तदुच्यते शास्त्रीये तु व्यवहारे यद्यपि बुद्धिपूर्वकारी पुरुषः पशूनामपेक्षया विवेकी अस्ति बुद्धिपूर्वकारी किं न अविदित्वा आत्मनः परलोकसम्बन्धम् अधिक्रियते अत्र अन्वयकर्तव्यः वाक्ये अन्वयक्लेशः भवति आत्मनः परलोकसम्बन्धम् अविदित्वा कर्मणि न अधिक्रियते यद्यपि इति अन्वयकर्तव्यः कर्मसु कर्मणि नास्ति योजनीयं अध्यार्तव्यं शास्त्रीये तु व्यवहारे अध्यार्तव्यम् इति नास्ति शास्त्रीयो व्यवहारो नाम यागाद्यनुष्ठानं सन्ध्यावन्दनाद्यनुष्ठानम् आरभ्य सर्वं शास्त्रीयो व्यवहारः शास्त्रेण चोदितत्वात् क्रियते तादृशे व्यवहारे अयं बुद्धिपूर्वकारी वर्तते का बुद्धिः तत्र पूर्वमपेक्ष्यते आत्मनः परलोकसम्बन्धो वर्तते एतत् शरीरनाशेपि आत्मा नष्टः इति न तस्य इतोपि अग्रे अन्यशरीरसम्बन्धो भवति इति निश्चिनोति न अविदित्वा आत्मनः परलोकसम्बन्धम् अधिक्रियते आत्मनः परलोकसम्बन्धो वर्तते इति अविदित्वा अज्ञात्वा अधिकारं न प्राप्नोति कर्मणि न अधिक्रियते तथापि न वेदान्तवेद्यम् अशनायाद्यतीतम् अपेतब्रह्मक्षत्रादिभेदम् असंसारी आत्मतत्त्वम् अधिकारे अपेक्षते वा असंसारी आत्मस्वरूपं ज्ञातव्यं वा तदेव उच्यते अग्रे अनुपयोगात् अधिकारविरोधाच्च उपयोगो नास्ति इत्येव तावन्मात्रं न असंसारी आत्मतत्त्वं ज्ञातं चेत् तदनन्तरम् अधिकारे एव न भविष्यति अतः तादृशम् आत्मतत्त्वज्ञानं तस्य नापेक्षते न भवेदेव इत्येव किमुक्तं वेदान्तवेद्यं वेदान्तैकवेद्यम् अशनायाद्यतीतम् अशनाय नाम क्षुत् इत्यर्थः अशनाय पिपासा शरीरधर्माः अशनाया अशनाये अशनायाः एवं पदम् अशनाय इति चतुर्थी न अशनाया अशनाये आकारान्त स्त्रीलिङ्गशब्दः वैदिकशब्दः अशनाया पिपासे अन्नवार्जयत् इत्यस्ति ऐतरेये अस्ति अशनाया पिपासाभ्यां शरीरधर्मः तद् मनसि तत् तैत्तिरीयप्रयोगम् ऐतरेयप्रयोगम् ऐतरेयोपनिषदि एवं सन्दर्भः अस्ति तद् मनसि निधाय लिख्यते भाष्यकारैः एते सर्वे अनात्मधर्माः तादृशधर्मभ्यः अतीतं धर्मेभ्यः अतीतं अशनायाद्यतीतम् अपेतब्रह्मक्षत्रादिभेदं ब्राह्मणः क्षत्रियः इत्यादि भेदशून्यम् आत्मतत्त्वम् एवम् अपेतः ब्रह्मक्षत्रादिभेदः यस्मात् तत् ब्राह्मणः क्षत्रियः इत्यादि भेदशून्यम् आत्मतत्त्वम् असंसारी आत्मतत्त्वं संसारसङ्गवर्जितम् आत्मतत्त्वम् अधिकारे अपेक्षते वा न अपेक्षते अनुपयोगात् अधिकारविरोधाच्च प्राक्च तथा भूतात्मविज्ञानात् प्रवर्तमानं शास्त्रम् अविद्यावद् विषयत्वं नातिवर्तते इति पुनः निगमनं क्रियते पुनः अधिकाशङ्का कृता खलु तामपि आशङ्कां विनिवार्य इदानीं पुनः निगमनं क्रियते प्राक्च तथा भूतात्मविज्ञानात् प्राक् असंसारी आत्मविज्ञानं यदा ध्यायते ततः पूर्वं प्रवर्तमानं शास्त्रं पूर्वमेव शास्त्रं प्रवर्तते तद् उत्पन्नं चेत् किमर्थं शास्त्रं प्रवर्तते न शास्त्रं न शास्ता इत्येव भविष्यति तस्मात् तथाविध आत्मविज्ञानस्य उत्पत्तेः पूर्वं प्रवर्तमानं शास्त्रम् अविद्यावद् विषयत्वं न अतिवर्तते अविद्यावन्तमाश्रित्यैव प्रवर्तन्ते इति स्थितिं न जहाति इत्यर्थः अविद्यावद् विषयत्वं नातिवर्तते तस्मात् सम्यगेव उक्तं सर्वाणि शास्त्राणि
विधिप्रतिषेधपराणि मोक्षपराणि च शास्त्राणि अविद्यावत् विषयाण्येव इति। विद्या उत्पन्ना चेत् तस्य शास्त्रस्य अनुपयोगः तदेव प्रदर्शयति। तथा हि ब्राह्मणो यजेत इत्यादीनि शास्त्राणि आत्मनि वर्ण आश्रम वयोवस्था विशेषाध्यासमाश्रित्य प्रवर्तन्ते। वयोवस्थादि विशेषाध्यासमाश्रित्य प्रवर्तन्ते जातं वा? ब्राह्मणो यजेत इति शास्त्रम् अस्ति। इत्यादीनि शास्त्राणि तर्हि अस्मिन् अनेन शास्त्रेण विधीयमाने यागे सामान्यतः किञ्चित् वाक्यम् उदाहरणं तावदेव तत्र ब्राह्मणस्यैव खलु अधिकारः। ब्राह्मणस्यैव अधिकारः इत्युक्ते ब्राह्मणत्वाभ्यासः यस्य वर्तते तस्य खलु तत्र प्रवृत्तिर्भवति। तत्र परे आक्षिपन्ति शास्त्राण्यपि ब्राह्मणो यजेत इत्यादीनि शास्त्राण्यपि अभ्यासं पुरस्कृत्य प्रवर्तन्ते इत्युच्यते चेत् शास्त्रविधेः साङ्कर्यं भविष्यति इति आक्षिपन्ति। इत्युक्ते कस्यचित् शूद्रस्य अहं ब्राह्मणः इति भ्रमो जातः। अध्यासः खलु, अध्यासमाश्रित्य शास्त्रं प्रवर्तते, तं प्रवर्तयति इत्युक्ते तं प्रत्यपि इदं शास्त्रं प्रवर्तकं स्यात्। तर्हि कर्मकाण्डे यः सिद्धान्तः सः भज्येत इति। अध्यासमाश्रित्य शास्त्रं कार्यं कारयति अनुष्ठापयति इति यदि उच्यते भ्रमस्तु सर्वस्यापि भवेत्। अब्राह्मणस्य अहं ब्राह्मणः इति भ्रमो जातः, झटिति शास्त्रं तम् अनुष्ठापयति। ब्राह्मणस्यापि सतः अहं न ब्राह्मणः इति भ्रमो जातः। भवन्ति खलु ब्रह्मबन्धवः इति भवन्ति बहवः, अहं तु ब्राह्मणः इति नास्मि इति वदति। तर्हि तस्य अद्य तु अहं ब्राह्मणो न इति मम चिन्तनमस्ति, तर्हि सन्ध्यावन्दनादिकं नापेक्षते इति वा इति स्यात् खलु इति। तर्हि समाधानं किं वक्तव्यं? कथं परिहारः भवति? नाम यः अध्यासः ब्राह्मणस्य ब्राह्मणः इति यः अध्यासः तदु प्रातिभासिक अनेन सम्यगेव उक्तं। तत्र अध्यासेपि विभागः अस्ति। अध्यस्ते अध्यस्थं ब्राह्मणत्वम् आदाय प्रवर्तते इत्युक्ते अध्यस्थं ब्राह्मणत्वं प्रातिभासिकं न भवेत्, व्यावहारिकं भवेत्। वस्तुगत्या ब्राह्मण इति लोके शास्त्रेण यः निर्मीयते तस्य आत्मनि यः ब्राह्मणत्वाभ्यासः सः शास्त्रमूलकः खलु, तस्मात् सः व्यावहारिकः। इतरस्य तु प्रातिभासिकः। तस्मात् व्यावहारिकम् अभ्यासं ब्राह्मणत्वाभ्यासं पुरस्कृत्य शास्त्राणि प्रवर्तन्ते इति वक्तव्यम्। इदानीं साङ्कर्यं न भवति। ब्राह्मणो यजेत इत्यादीनि शास्त्राणि आत्मनि वर्णाश्रम वयोवस्था वर्णविशेषं पुरस्कृत्य अनेकानि शास्त्राणि वर्णधर्माः वर्णं पुरस्कृत्य विधिनिषेधाः प्रवर्तन्ते। एवं आश्रमं पुरस्कृत्य एवं खलु आश्रमधर्माः प्रवर्तन्ते। अनन्तरम् अवस्था वयोविशेषं पुरस्कृत्य अस्मिन् वयसि इदं कर्तव्यम् इति अष्टमे उपनयनम् इत्यादि शास्त्रं प्रवर्तते। अवस्थाविशेषः इत्युक्ते एवं तदपि भवति। इदं भामत्यां किम् उदाहृतं ज्ञायते वा? अवस्थाविशेषं पुरस्कृत्य इत्यस्य उदाहरणम् उक्तम्। अप्रतिसमाधेयव्याधीनां जलादिप्रवेशेन प्राणत्यागः इत्यादि शास्त्राणि इति। अयम् अवस्थाविशेषः, यस्य व्याधिः इदानीं कलियुगे तथा अधिकारो नास्ति, युगान्तरे इति भाति। प्राणत्यागे अधिकारः दीयते। अप्रतिसमाधेयव्याधीनाम् अन्येन न कर्तव्यं, स्वयं यदि यस्य तु व्याधिः नैव शाम्यति इति निश्चयः जातः, अनेन शरीरेण इतः परं मम कोऽपि पुरुषार्थो न सिद्ध्यति इति यस्य निर्णयो जातः,
तेन जलादिप्रवेशेन प्राणत्यागः कर्तुं शक्यते इत्येकं शास्त्रम्। अयम् अवस्थाविशेषः एवम्। इदमपि यथाशक्तिन्यायोपि अवस्थाविशेषं पुरस्कृत्य एव प्रवर्तते। अस्याम् अवस्थायां स्नानं मास्तु, स्नानं विनैव श्राद्धमनुष्ठीयताम् उच्यते खलु। यथाशक्ति न्यायेन प्रवर्तमानं सर्वमपि शास्त्रम् अवस्थाविशेषं पुरस्कृत्य प्रवर्तन्ते। एवञ्च एतत् सर्वम् आत्मनि अध्यस्तम् इति। अध्यासो नाम एतावता अयम् अंशः समाप्तः। अध्यासो नाम अतस्मिन् तद्बुद्धिरित्यवोचाम। पूर्वं यद् अध्यासलक्षणम् उक्तं तस्यैव इदानीं संक्षेपेण अवोचाम वयम् उक्तवन्तः। अवोचाम बहु भूतकाले प्रयोगः। अवोचाम उक्तवन्तः। किमुक्तवन्तः? अतस्मिन् तद्बुद्धिः। अतस्मिन् कथं विग्रहः? कथं विग्रहः? अतस्मिन् न विद्यते तत् यस्मिन् तत् अतत् तस्मिन् एवं वक्तव्यम्। शुक्तौ रजतं न विद्यते, न विद्यते तत् रजतं यस्मिन् शुक्तिकाशकले। शुक्तिकाशकले इति किमर्थम् उच्यते ज्ञायते वा? पुल्लिङ्गं भवतु इति पुल्लिङ्गार्थं। न विद्यते तत् यस्मिन् शुक्तिकाशकले तत् शुक्तिकाशकलम् अतत् तस्मिन् अतस्मिन् तद् किं तद्बुद्धि रजतबुद्धि। अध्यासो नाम अतस्मिन् तद्बुद्धिरित्यवोचाम। तद्यथा पुत्रभार्यादिषु विकलेषु सकलेषु वा अहमेव विकलः सकलो वा इति बाह्यधर्मान् आत्मन्यध्यस्यति तथा देहधर्मान् स्थूलोऽहं कृशोऽहं गौरोऽहं तिष्ठामि गच्छामि लङ्घयामि च इति तथा इन्द्रियधर्मान् मूकः काणः क्लीबः बधिरः अन्धोऽहमिति तथा अन्तःकरणधर्मान् कामसङ्कल्पविचिकित्साध्यवसायादीन्। जातं वा? अध्यासस्य स्थलानि प्रदर्शितानि। केषां केषाम् अध्यासो भवति आत्मनि इत्युक्ते आत्मव्यतिरिक्तानां सर्वेषामपि अध्यासः सम्भाव्यते। आत्मव्यतिरिक्तं नाम प्रथमतः आत्मना सह अत्यन्तसम्बद्धं किमस्ति इत्युक्ते अन्तःकरणम्, इतोपि किञ्चित् अग्रे इन्द्रियम्, इतोपि शरीरम्, इतोपि भार्यापुत्रादयः बहिः। एवं क्रमः अस्ति इति उच्यते। क्रमेणैव अध्यासः। अन्तःकरणाध्यासशून्यस्य शरीराध्यासो न भवति। एवं वा? अध्यासो नास्ति इत्युक्ते अहम् इत्येव प्रतीतिर्नास्ति इत्यर्थः। अन्तःकरणाध्यासशून्यस्य इन्द्रियाध्यासो न भवति, इन्द्रियाध्यासशून्यस्य शरीराध्यासो न भवति, शरीराध्यासशून्यस्य पुत्रभार्यादि अध्यासः ममत्वाध्यासो न भवति। बाह्येषु ममत्वाध्यासः, अन्यत्र अहमित्येव अध्यासः। एवं द्वेधा भवति। तत्र शरीरादिषु उभयथापि अध्यासः। अहम् इति मम इति च शरीरत्वेन रूपेण अध्यासश्चेत् मम इत्यध्यासः, स्थूलत्वादिरूपेण चेत् अहम् इत्यध्यासः तत्र भिद्यते। अध्यस्यतावच्छेदकं भिद्यते। येन रूपेण अध्यासः तद् अध्यस्यतावच्छेदकं। शरीरस्य शरीरत्वेन रूपेण अध्यासश्चेत् मम इत्येव। किमर्थम्? अहं शरीरम् इति प्रतीतिर् नास्ति। अहं शरीरम् इति कोऽपि न वदति, मम शरीरम् इत्येव। तत्र पूर्वानुभवाहितसंस्कारानुसारेण इत्येव, अन्यत् कोऽपि नियमो नास्ति। शरीरत्वेन रूपेण अध्यासश्चेत् शरीरत्वं तत्र अध्यस्यतावच्छेदकम्। अध्यस्यता कुत्र अस्ति? शरीरस्य खलु। अध्यासप्रतियोगी यस्य अध्यासः सः तन्निष्ठो धर्मः अध्यस्यतावच्छेदकः। शरीरत्वेन अध्यासश्चेत् मम इति, स्थूलत्वेन अध्यासश्चेत् स्थूलत्वेन शरीरस्यैव अध्यासः तदा अहम् इति। अहं स्थूलः, मम स्थूलः इति न, अहं स्थूलः इत्येव। एवं विवेचनं कर्तव्यम्। इन्द्रियादीनाम् अध्यासोऽपि एवमेव। अहं पश्यामि इति इन्द्रियाध्यासः। अहम् इति इन्द्रियमेव। इन्द्रियधर्मं दर्शनं,
चाक्षुषज्ञानम् इन्द्रियधर्मः इन्द्रियस्य इन्द्रियकृतं खलु तत् तस्मात् इन्द्रियधर्मः इति उच्यते। तर्हि इन्द्रियधर्म किं प्रत्यक्षज्ञानजनकत्वेन इन्द्रियस्य अध्यासः, प्रत्यक्षज्ञानजनकत्वेन रूपज्ञानजनकत्वेन चक्षुषः अध्यासः। तत्रापि इन्द्रियत्वेन अध्यासश्चेत् इन्द्रियत्वं यदा अध्यस्य तावच्छेदकं तदा मम इत्येव अध्यासः। मम इन्द्रियम् इत्येव, अहम् इन्द्रियम् इति नास्ति, परन्तु अहं पश्यामि इत्यस्ति। पश्यामि इति तु इन्द्रियधर्मः, सम्बन्धस्य अध्यासः, सम्बन्धस्य अध्यासः इति वा सम्बन्धित्वेन धर्मिणः अध्यासः इति वा वक्तुं शक्यते। भेदसम्बन्धवत्वेन अन्यत्रापि अभेदसम्बन्धः तादात्म्यसम्बन्धस्तु अस्ति। तत्र संसर्गाध्यासः धर्म्यध्यासः इति द्वेधा उच्यते। तत्र संसर्गाध्यासः इति भेदसंसर्गस्य अध्यासः, भेदसंसर्गं पुरस्कृत्य अध्यासः इत्येव अभिप्रायः। वस्तुगत्या सर्वत्र अध्यासस्थले संसर्गस्य अध्यासो नास्ति इति न। अहं स्थूलः इत्ययं संसर्गाध्यासो न इति ग्रन्थेषु लिखन्ति, परन्तु तस्य अभिप्रायः कः इत्युक्ते भेदसंसर्गस्य तत्र ग्रहणं नास्ति, अभेदसंसर्ग एव। तादात्म्यम्, अभेदो नाम अस्माकं रीत्या तादात्म्यं, भेदाभेदरूपं तादात्म्यम् इत्यर्थः इति। इन्द्रियाध्यासस्य उदाहरणे वक्तव्ये भाष्यकारैः किं कृतं, मूकः काणः क्लीबः बधिरः अन्धः इति उदाहरणम्। एतत् किमर्थं पश्यामि शृणोमि एवं कर्तुं शक्यमासीत् खलु इति शङ्का व्याख्याकारैः उत्थाप्यते। मूकः इति किमर्थं, मूकः इत्यत्र कर्मेन्द्रियं, वक्तुम् असमर्थः, वागिन्द्रिय किं वदामि इत्यध्यासः इति शक्यते खलु। मूकः इति किमर्थं, भाषणं करोमि, तद्यथा वागिन्द्रियाध्यासवशात् भाषणं करोमि इति व्यवहारः। काणः क्लीबः सर्व इन्द्रियाध्यास, तत्र इन्द्रियस्य असामर्थ्ये सति या प्रतीतिर्जायते सा उदाह्रियते भाष्यकारैः। प्रश्नस्तु कः, इन्द्रियस्य व्यापारे सति या प्रतीतिर्जायते सा अपि उदाहर्तुं शक्यते खलु। इन्द्रियस्य सामर्थ्ये सति इन्द्रियेण यत् कार्यं जायते तत् कार्यमादाय अध्यासस्य उदाहरणं किमर्थं न प्रदर्श्यते इति। तद् सः अध्यासो नास्ति वा इत्युक्ते सोऽपि प्रदर्शयितुं शक्यते एव। पश्यामि शृणोमि इत्यादिकमपि प्रदर्शयितुं शक्यते एव। किमर्थं तत्र न पश्यामि इत्युक्ते द्रष्टुं न शक्नोमि, अन्धोऽहम् इति किमर्थम् उदाहरणं। तत्र एकं कारणं वदन्ति, पश्यामि इत्युक्ते इन्द्रियस्य व्यापारो नापेक्षते इति न, परन्तु कदाचित् आत्मनः एव दर्शनसामर्थ्यम्, आत्मा तु स्वप्रकाशः खलु, दर्शनं श्रवणम् इत्येतत् सर्वं ज्ञानं, तर्हि आत्मनेव साक्षात् व्यापारः तत्र इत्यपि शङ्का स्यात् कस्यचित्। दर्शनं श्रवणम् इत्येतत् सर्वं ज्ञानरूपम् इति कृत्वा स्वप्रकाशस्य आत्मनः साक्षात् सम्बन्धेनैव एतत् सर्वं भवति। इन्द्रियस्य मध्ये व्यवहारो मास्तु इत्यपि कश्चित् उपरि शङ्कां कुर्यात्। शब्दविषयकं यत् ज्ञानम् आत्मसम्बन्धेन जायते तत् श्रवणम् इति संज्ञया व्यवह्रियते। रूपसम्बन्धी यत् ज्ञानम् आत्मसम्बन्धेन जायते स्वप्रकाशस्य आत्मनः सम्बन्धेन, इत्युक्ते स्वप्रकाशस्य आत्मनः रूपादिपदार्थेन सम्बन्धे सति जायमानं ज्ञानं दर्शनं, शब्दादिपदार्थेन सह जायमानं सम्बन्धे सति जायमानं ज्ञानं श्रवणम् इत्येव स्यात्। मध्ये इन्द्रियव्यापार एव मास्तु न सम्बन्धे जाते इति मया उक्तं। सम्बन्धविशेषः अपेक्षते इत्येव अस्तु, प्रतिकर्मव्यवस्था इत्येव प्रतिकर्मव्यवस्था अस्तु इति कश्चित् उपरिशा आशङ्कां कदाचित् कुर्यात्। तस्मात् आत्मनेव अयं धर्मः, ज्ञानम् आत्मस्वरूपम् इति, आत्मन एव स्वरूपम् इति मत्वा अयम् इन्द्रियधर्म एव न इति शङ्का स्यात्। तदर्थम् उक्तम्, इदं
उच्यते चेत् अवश्यम् अयम् इन्द्रियधर्म एव। काणत्वं बधिरत्वं क्लीबत्वम् अन्धत्वम् अन्धः इत्युक्ते दर्शनशक्तिर्नास्ति इति खलु अन्धत्वं दर्शनशक्तिरहितः खलु अन्धः इत्युच्यते। तर्हि दर्शनशक्तिरहितत्वं कथं वक्तव्यं स्वप्रकाशस्य आत्मनः पश्यामि इति व्यवहारस्तु उपपादयितुं शक्यते। तत्र नैव दृश्यते कुतः सम्बन्धविशेषाभावः इति। तर्हि मध्ये कश्चित् अस्ति इति ज्ञायते। अत एव ज्ञायते आत्मनः यदि साक्षात् सम्बन्धः सर्वत्र सम्भाव्यते तर्हि अन्धत्वादिकं नैव निरूपयितुं शक्यते। विज्ञानवत्त्वं कथञ्चित् भवता निरूप्येत अन्धत्वं कथं निरूप्यते। अन्ततो गत्वा किं भवति अन्धत्वादिनिरूपणायैव मध्ये इन्द्रियापेक्षा इति लभ्यते। इन्द्रियस्य असामर्थ्यादेव अन्धत्वं निरूपणीयं न तु आत्मनः असामर्थ्यात्। अतः अन्धत्वनिरूपणाय अन्ततो गत्वा अवश्यं मध्ये इन्द्रियस्य प्रवेशः कर्तव्यः। इन्द्रियस्तु इन्द्रियं कार्यं न करोति अत एव अन्धः इति। अतः इदं यदा उदाह्रियते स्पष्टतरं भवति इति इन्द्रियाध्यासः काणत्वाध्यासः। अहं का इत्युक्ते इन्द्रियव्यापारम् अनालोच्य अहम् अन्धः इति कस्यचित् प्रतीतिर्भवति वा। इन्द्रियव्यापारम् अनालोच्य अहम् अन्धः इति प्रतीतिर्न भवति इति अयं विशेषः। दर्शनस्थले इन्द्रियव्यापारम् अनालोच्यापि पश्यामि इति व्यवहारो भवति कदाचित्। अन्धः इति वक्तव्यं चेत् इन्द्रियव्यापारः अवश्यम् आलोचनीयः इत्यस्ति। तस्मात् तदुदाहृतम् इति। अन्यत् सर्वं स्पष्टं। पुत्रभार्यादिषु विकलेषु सकलेषु वा तेषां कश्चित् क्लेशः वैकल्यं नाम क्लेशः तेषां कश्चित् क्लेशो जातश्चेत् ममैव अयं क्लेशः इति अनुभवो जायते। तेषां क्लेशो न जातश्चेदपि कदाचित् जायते इत्यपि अस्ति। बालानाम् उदाहरणं वदामि क्लेशविषये मास्तु तदपेक्षया उत्कर्षविषये निरूपयितुं शक्यते। बालस्तु अत्यन्तं समर्थः कश्चित् चिन्तयतु गाने निपुणः अत्यन्तं बालस्तु वर्तते सः गाने निपुणः सः गायति महान्तं पुरस्कारं प्राप्नोति तस्य मया पुरस्कारप्राप्त इत्येव तेन न ज्ञायते कदाचित्। अस्य पिता तु एवं विजृम्भते खलु ममैव पुरस्कारप्राप्तः इति। बालस्य अहं पुरस्कृतोऽस्मि इति बालस्य बुद्धिर्नास्ति बालत्वादेव तेन सम्यक् गानम् उपस्थापितं तावदेव पुरस्कारः तु तस्य प्राप्तः। विजृम्भति कः विजृम्भते पिता विजृम्भते एवमस्मि इति पुत्रस्य पुरस्कारवशात् अहमेव पुरस्कृतः इति। पुत्रस्यापि पुरस्कृतत्वबुद्धिरस्ति पितुरपि अस्ति चेत् तत्रत्य धर्मः आगच्छति इति वा। इदानीं पुत्रस्य पुरस्कारेण साक्षादेव अत्र अनिर्वचनीयं पुरस्कृतत्वम् अत्र उत्पन्नम् एवं भवति किल। एवञ्च पुत्रभार्यादिषु सकलेषु विकलेषु वा अहमेव विकलः सकलो इति बाह्यधर्मान् आत्मन्यध्यस्यति तदा एव दुःखसुखादिकं भवति। अयम् अध्यासः निवर्तते चेत् तदनन्तरं सुखदुःखादिकं नास्ति। कस्यचित् पुत्रो वर्तते दुष्टः दृश्यते मम पुत्रः खलु इति तस्य दौष्ट्येन यत् भवति ममैव दौष्ट्यम् इति सः चिन्तयति। उपदेशः कृतः दण्डनं ताडनं सर्वं कृतम् इतोपि सः सम्यक् न भवति इति मन्यताम्। किञ्चित् अनन्तरं किं भवति उपेक्ष्यते मम पुत्रः इति भावनैव निवर्तते इति मन्यताम्। तदनन्तरं सुखं दुःखं वा किमपि नास्ति कश्चित् किमपि करोतु सः तावदेव सुखं दुःखं वा नास्ति सुखं वा दुःखं वा किमपि नास्ति एतावत्पर्यन्तम् आसीत्। तर्हि किं अनेन अन्वयव्यतिरेकपरीक्षया किं जायते अभिमानविशेषपुरस्कृतवशादेव अभिमाने निवृत्ते तत्कृतं सुखदुःखादिकं नैव जायते। अयं विषयः अन्ते समन्वयाधिकरणस्य अन्ते उच्यते। यस्य तु कुण्डलित्वाभिमानवतः तादृशकुण्डलित्वाभिमानकृतं सुखं वा दुःखं वा दृष्टं तस्यैव कुण्डलित्वाभिमानशून्यस्य तदेव सुखं दुःखं वा ततः परं न दृश्यते। अहं कुण्डली एतादृशं कुण्डलं मम अस्ति इति अभिमानेन यत् सुखं वा दुःखं वा तस्य कुण्डलस्य कश्चित् प्रशंसां करोति सुखं जायते निन्दां करोति दुःखं जायते एतत् सर्वं दृष्टम् अभिमाने निवृत्ते न भवति इति अध्यासमूलकः सर्वोऽप्ययं व्यवहारः इति निर्णयितुं शक्यते। जातं वा तद्यथा पुत्रभार्यादिषु विकलेषु सकलेषु वा अहमेव विकलः सकलो वा इति बाह्यधर्मान् बाह्यमिति शरीरापेक्षया बाह्यमिति अभिप्रायः
लोके बाह्यम् इति व्यवहारः शरीरापेक्षया बहिरिन्द्रियम् इति उच्यते खलु न्यायशास्त्रे। किं बहिः अन्तः खलु इन्द्रियमस्ति। शरीरापेक्षया बहिर्विद्यमानानां बाह्यानां विषयाणां ग्राहकम् इति बाह्य सकलो बाह्यधर्मान् आत्मन्यध्यस्यति तथा देहधर्मान् स्थूलोऽहं कृशोऽहं गौरोऽहं तिष्ठामि गच्छामि लङ्घयामि च इति तथा इन्द्रियधर्मान् मूकः काणः क्लीबः बधिरः अन्धोऽहमिति तथा अन्तःकरणधर्मान् कामसङ्कल्पविचिकित्साध्यवसायादीन् एवम् इति इतः परं किञ्चित् अग्रे अनन्तरं श्वः उपसंहरामः इदम्।